आद्य ब्रह्मणः द्वितीय परार्धे श्वेतवराह कल्पे वैवस्वतमन्तरे कलियुगे प्रथमे पादे प्रविशद्वीपे रमणकृषेत्रखण्डे समस्त देवता ब्राह्मण हरिहर गुरुचरण सन्निधौ वर्तमान व्यावहारिक चान्द्रमानेन विश्वावसनाम संवत्सरे उत्तरायणे गिरीश्वरदौ ज्येष्ठमासे शुक्लपक्षे पंचम्याम् अद्य स्थिरवासरे शुभवासरे शुभनक्षत्रे सूर्योदये शुभकर्ण एवं रमसे संक्षिप्तायां शुभतिथौ उदमानस्य गोत्रोद्भवस्य कौन्यस्य गोत्रोद्भवस्य श्रवणकुमार नामधेयस्य श्रवणानक्षत्रे मकरराशौ जातस्य धर्मपत्नी बिन्दु माधवी नाम्न्याः भरणी नक्षत्रे मेषराशौ जातायाः यशस्विनी नाम्न्याः मूला नक्षत्रे वृश्चिकराशौ जातस्याः कौन्यस्य गोत्रायाः सुशीला देवी नाम्न्याः गोत्रस्य పేరు కూడా భలే ఉన్నాయి సుశీలా ఇద్దరు హీరో హీరోయిన్ల లాగా సకుటుంబస్య చెప్పండి మమ సహ కుటుంబస్య క్షేమ ధైర్య విజయ ఇద్దరు కనెక్షన్ ఉంది మీ పూర్వజన్మ సహ కుటుంబస్య ఇష్టదేవత కులదేవత ప్రసాద సిద్ధ్యర్థం విశేషతః సర్వదేవత స్వరూప మాతృదేవత పాదుక పూజాంగత్వేన సర్వకార్య దిగ్విజయ సిద్ధ్యర్థం మహాగణపతి పూజాం కరిష్యే. నెక్స్ట్ జన్మలో అమ్మ నెక్స్ట్ జన్మలో కూడా మీరు అబ్బాయి అమ్మాయి పుట్టాలి మళ్ళీ మీకు అక్కడ మళ్ళీ కనెక్ట్ చేయాలి. तदंग कलशाराधनं च करिष्ये कलशं गन्धपुष्पाक्षतैरभ्यर्चिता आपोगायितं सर्वं विश्वा भूतान्यापः प्राणावा आपः प्रसव आपो नमापो मृतमापः सम्राडापो विराडापः स्वराडापः छन्दागस्यापो ज्योतिर्ष्यापो यजुर्ष्यापः सत्यमापः सर्वा देवता आपो सर्वा देवता आपो भूर्भुवः स्वरापो कलशस्थितवर्णाय नमः सर्वोपचार पूजा समर्पयामि. कलशोदकेन पूजा द्रव्याणि देवम् आत्मानं च सम्प्रोक्ष्य ओम गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः श्रीरसादनं वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. गणेशाय नमः ध्यायामि गणेशाय नमः आवाहयामि गणेशाय नमः पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं मुखे शुद्ध आचमनीयं समर्पयामि. ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टवान् तस्तनूभिः ऋषेम देवैः दय्यायुः. स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा पूजा विश्ववेदाः स्वस्ति विस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु. ओम शान्ति शान्ति शान्तिः. नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हन्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं